पुरुषसूक्तम्। श्रीगुरुभ्यो नमः। हरि ओम्। तच्चयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं सन्नो अस्तु द्विपदे सञ्चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येशानः यदन्येनातिरोहति एतावानस्य महिमा अतो जायाहंसपुरुषः पादोऽस्येह भवात् पुनः पादोऽस्ये विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्त उदैत्पुरुषः पादोऽस्येहात् भवात् पुनः ततो विश्वं व्यक्रामत् शासनानसने अभि तस्मात् विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासिताज्यं ग्रीष्म इद्मः शरत्तविः सप्तास्यासम्परिदयः त्रिसप्तः समिदकृता देवायज्ञं तन्वाना अबध्नन् पुरुषं पशुं तैर्यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमक्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्मात् यज्ञात् सर्वहुतः संवृतं वृषदाज्यं पशुकं स्थागुं चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः ऋचः सामानि जग्जिरे छन्दाहंसि जग्जिरे तस्मात् छन्दाहंसि जग्जिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त ये केचो भयादतः गावो जग्निरे तस्मात् तस्मात् जाता अजावयः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य गौ बाहु कावूरुपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यद्वैषः पद्भ्यां सूत्रो अजायत चन्द्रमा मनसो जातः। चक्षो सूर्यो अजायत। मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत। नाभ्या आसीदन्तरिक्षं शीर्ष्णो समवर्तत। पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकाकम् अकल्पयन्। वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे। सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्त्यदास्ते। धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिचस्त्रतस्त्र। तमेवं विद्वानमृत इह भवति नान्यपन्था अयनाय विद्यते। यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन्। तेहनाहं महिमानसचन्ते। यत्र पूर्वे साध्या सन्ति देवा अद्य सम्भूतपृथिव्यैरसाश्च। विश्वकर्मणः समवर्तदादि तस्य त्वष्टा विदधद्रूपमेति। तत्पुरुषस्य विश्वमाजानमग्रे। वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्था। तमेवं विद्वानमृत इह भवति नान्यपन्था विद्यते यनाय। प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते। तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः। यो देवेभ्य आदपति यो देवानां पुरोहितः। पूर्वो यो देवेभ्यो जातः। नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्त। देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे। त्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यातम्। इष्टं मनीषान अमुं मनीषान सर्वं मनीषान। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु।